ओम अवनीकृतजानुमण्डल कवलसदृशं शिरास्याधाय दक्षिणेन पाणिना स्वर्णकलशं धारयित्वा यजमानो वदेत। ओम दीर्घानागानदियो गिरयः विष्टुपदानि च तेनायुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुरस्ति भवन्तः ब्रुवन्तु तेनायुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुरस्तु। ओम दीर्घानागानदियो गिरयः विष्टुपदानि च तेनायुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुरस्ति भवन्तः ब्रुवन्तु तेनायुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुरस्तु। तृतीयवारं ओम दीर्घानागानदियो गिरयः विष्टुपदानि च तेनायुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुरस्ति भवन्तः ब्रुवन्तु तेनायुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुरस्तु। હવે આપ બંને જણાએ બોલવાનું છે તથાસ્તુ. બોલો તથાસ્તુ. ઇતિ પ્રતિવચનમ.